श्रीभगवानुवाच सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृतेक्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसेन्निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय
स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् ऊरकुम्भकरेच्चकैः विपर्ययेणापि शनैः अभ्यसे निर्जितेन्द्रियः सम आसन आसीनः समकायो यथा सुखम् हस्तावुत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम्